मी संकोच वस्तु अहं पुस्तकालयस्य विषये ज्ञानं प्राप्तुम् इच्छामि। तर्हि चलामः पुस्तकालयं गच्छामः। एषः पुस्तकालयस्य ग्रन्थपाला श्रीयुत पाटिल महोदय अस्ति। नमस्कारः महोदय। नमस्कारः। यदि तुभ्यं पुस्तकानां विषये किमपि ज्ञानम् आवश्यकं तर्हि श्री पाटिल महोदयं पृच्छतु। अत्र पुस्तकालयस्य नोन्दिनी कृते पीठिका अस्ति। धन्यवादः। एषा शिक्षकानाम् अध्ययनस्थल अस्ति। अत्र नूतनानि पुस्तकानि उपलब्धाः सन्ति। तानि पट्टिकायां प्रदर्श्यन्ते। सः तात्विकः सङ्गणककक्ष अस्ति। 6 सङ्गणकानि इथे सन्ति। इथे त्वम् अन्वेषयितुं शक्नोषि। अनुसन्धानपत्रिकाः, लेखाः च इतरा विद्यमानाः ज्ञानस्य इण्टर्नेट् उपयोगेन प्राप्तवान्। इथे प्रदर्शिता वेब्सैटाः तव सहायका भविष्यन्ति। अत्र स्नातकोत्तरविभागस्य सर्वाधुनिकानि पुस्तकानि उपलब्धाः सन्ति। तेषु भावप्रकाश, निघण्टु, शारङ्गधर, अमरकोशाः च एतादृशाः बहवः पुस्तकानि सन्ति। अयम् अस्माकं पुस्तकालयस्य स्नातकविभागः अस्ति। अत्र पुस्तककपाटिकासु स्थापितानाम् अनुक्रमणिका एषा एव। अत्र चरकसंहिता, सुश्रुतसंहिता इत्यादि बहूनि पुस्तकानि प्राप्नुम्। आधुनिकविज्ञानविषये पुस्तकानि अपि वयं प्राप्नुम्। नामकृते अभ्यासार्थं प्रातः 6 वादनतः रात्रि 8 वादनपर्यन्तं वाचनसमये उपलब्धः भवति। अत्र तासां कृते स्वतन्त्रस्वच्छतागृहः वर्तते। एषः बालकानां पठनकक्षः अस्ति। अत्र अध्ययनार्थं शान्तिपूर्णं वातावरणम् अस्ति। एवं प्रकारेण अहं ग्रन्थालयस्य परिचयं दत्ता अस्मि। भवत्याः शङ्का निरसनम् अभवत् इति मम आशा अस्ति। आं, धन्यवादः।